शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा
शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः
कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः
कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः
कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः
भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः
पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा
शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा
शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः
कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः
कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः
भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा